शांतिरेव शांतिः रामा शांतिरेव शांतिर्भवतु सर्वाणि शांतिर्भवतु। हरि ओम जगेन जगेन देवा धर्मानि शांति देवा। हरि ओम राजाधिराजाय पतयसाय नमो वयं श्रवणाय कुर्महे देवे कामान काम कामाय मह्यं कामेश्वरो ददातु कुबेराय मित्राय महाराजाधिराजाय नमः। हरि ओम सत्य साम्राज्यम भोजम स्वराज्यम वेराज्यम पार्वेशम राज्यम महाराज्यमाज्यम धर्मनित्याय च सर्वभौम सर्वयोग आदाता साता सदवे समन्तव्यसाय एकप्रति सदस्यलोको अवितो मरुत परिवितारो मरुतच वदन्ते आवेत तत्सगामसे विष्णुदेवा प्रभात सेवन्ति कालकुलजं पदपातलाब्धि तुलसी जलमंगलेवी सामोदयामि जगदीश्वरि। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। हरि ओम महालक्ष्मी च विद्महे विश्वपति कन्याकुमारी च धीमहि तन्नो देवी प्रचोदयात्। सुमन सुगंध सुमन ले सुमन सुगंध सुधा कोसल अर्पण करो माय करो सेवका मंत्र पुष्पांजलि समर्पयामि। यानि कानि च पापानि जन्मान्तराणि तानि तमेव माता सविता तमेव तमेव बन्धु तमेव तमेव विद्या तमेव तमेव सर्वं मम देव देव। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेन्द्रे यत्पूजितं मया देवी परिपूर्णं तदास्तु मे। ओ जगदम्बे भवानी।